जयसुमते स्वाहा ह्रस्वाय च वामनाय च स्वाहा नमो भगवते च मर्षीयते च स्वाहा नमो वृद्धाय च संवर्धने च स्वाहा नमो क्रियाय च प्रथमाय च स्वाहा माधवे च जराय च स्वाहा नमो शीघ्रियाय च शीघ्राय च स्वाहा ऊर्म्याय च अवश्यन्याय च स्वाहा नमोऽस्याय च द्वित्याय च स्वाहा नमो ज्येष्ठाय च कनिष्ठाय च स्वाहा नमो वरदाय च परजाय च स्वाहा मध्यमाय च वल्पाय च नमो स्वाहा जगन्याय च बुद्धियाय च स्वाहा नमः सौभ्याय च सर्वसव्याय च स्वाहा नमो याम्याय च खेम्याय च स्वाहा नमो वर्वर्याय च कल्याय च स्वाहा नमस्लोक्याय च वसान्याय च स्वाहा ओम नमो वन्याय च कक्षाय च स्वाहा नमस्रवाय च प्रतिस्रवाय च स्वाहा ओम नमः आशुषेनाय च हृदयसुराय च स्वाहा नमस्सूराय च अपविन्दते च स्वाहा नमो वर्मिने च वरोधिने च स्वाहा नमो बिल्दिने च कवचने च स्वाहा नमः श्रुताय च श्रुतशयनाय च स्वाहा नमो दुर्भ्याय च हनन्याय च स्वाहा नमो दृष्टवे च प्रमुषाय च स्वाहा नमो दुर्गाय च